सर्वेभ्यो नमस्कारः। नारायणाय नमः। श्रीगुरुभ्यो नमः। गीतगोविन्दस्य द्वितीया अष्टपदी श्रीकृष्णस्तुतिरस्ति। प्रथमं पद्यम्। श्रितकमलाकुचमण्डल धृतकुण्डल कलितललितवनमाल जय जय देव हरे। जयदेव कविः हरिं स्तौति। हे श्रितकमलाकुचमण्डल, हे धृतकुण्डल, हे कलितललितवनमाल, हे देव हरे त्वं जय जय। हे देव हे हरे त्वं जय जय। त्वं सर्वोत्कर्षेण वर्तस्व। अन्येषां सम्बोधनपदानाम् अर्थं जानीमः। हे श्रितकमलाकुचमण्डल। कमला श्रीदेवी विष्णुपत्नी। लक्ष्मीः पद्मालया पद्मा, कमला श्रीर्हरिप्रिया इति अमरकोशे नामानि। कुचयोः मण्डलं कुचमण्डलं, कमलायाः कुचमण्डलं कमलाकुचमण्डलं। श्रितम् आश्रितं धृतं कमलाकुचमण्डलं स्तनयुगलं कुचाभोगः। श्रितं कमलाकुचमण्डलं येन सह श्रितकमलाकुचमण्डलः। तत्सम्बुद्धौ श्रितकमलाकुचमण्डल परिरम्भणवेलायां लक्ष्म्याः कुचमण्डलं येन धृतं तादृश। पुनः किं भूत? धृतकुण्डल, धृते कुण्डले कर्णाभरणे येन तथा। तस्य सम्बुद्धौ धृतकुण्डल। मकराकृतिकुण्डलानि प्रसिद्धानि भगवतः। हे कुण्डलधारिन्। पुनः कीदृश? कलितललितवनमाल, वनमाला वनोद्भव पुष्परचिता माला। आजानुलम्बिनी माला सर्वऋतुकुसुमोज्ज्वला, मध्ये स्थूलकदम्बाढ्या वनमालेति कीर्तिता इति श्लोकोऽस्ति। आपादलम्बिनी माला वनमालेति तां विदुः, पत्रपुष्पमयी माला वनमाला प्रकीर्तिता इत्यपि कोशेषु। भगवान् श्रीकृष्णः वनमाली अस्ति किल, अतः कलितललितवनमाल। कलिता धृता स्वीकृता, ललिता सुन्दरी मनोहरा वनमाला येन। तत्सम्बुद्धौ कलितललितवनमाल। कलिता मनोहरा चरणपर्यन्त अवलम्बिनी पुष्पमाला येन तादृश। हे वनमालिन्, हे ललितमालाधर, जय जय देव हरे। जय जय देव हरे इत्यस्य आवृत्तिः सर्वेषु पद्येषु भवति। हे हरे हे देव जय जय। हे शरणागत सकलजनरमण त्वं जययुक्तो भव, सर्वोत्कर्षेण वर्तस्व। श्रितकमलाकुचमण्डल धृतकुण्डल कलितललितवनमाल जय जय देव हरे। द्वितीयं पद्यम्। दिनमणिमण्डलमण्डन भवखण्डन मुनिजनमानसहंस जय जय देव हरे। दिनमणिमण्डलमण्डन। दिनमणिः सूर्यः, दिनस्य अहनः मणिरिव। तस्य मण्डनम् अलङ्कारः भूषणं। सम्बोधने दिनमणिमण्डलमण्डन। भानुमण्डलालङ्करण सवितृमण्डलमध्यवर्तित्वात् सवितृमण्डलभूषण इति। ज्योतिषामपि तज्ज्योतिः ननु भगवान्। हे प्रकाशस्वरूप। भवखण्डन, भवं संसारं खण्डयति इति। तत्सम्बुद्धौ भवखण्डन संसारबन्धखण्डनकृत्, संसारनाशन। स्वभक्तानां भवं पुनर्जन्म खण्डयति इति। तथाविध संसारच्छेदक मोक्षदायक। मुनिजन मानसहंस, मुनयश्च ते जनाश्च, तेषां मानसानि तत्र हंसः।
तस्य सम्बोधने मुनिजनमानसहंस मुनीनां मानसे चित्ते ध्येयत्वात् हंसः परं ब्रह्म ऋषिमानसहंस मुनिजनानां मानसं मानसाख्यं सरः इव तस्मिन् मानससरसि स्थितहंस मुनीनां हृदयानि स्वच्छानि सन्ति हंसाः निर्मले मानससरोवरे निवसन्ति इति ख्यातिः अतः स्वच्छतया हृदयस्य मानससरोवरस्य च शब्दच्छलेन तुल्यता मननशीलानां मुनीनां निर्मले मानससरोवरे भगवान् हंसरूपेण विहरति इति भावः जय जय देव हरे त्वम् उत्कर्षम् आविष्कुरु दिनमणिमण्डलमण्डन भवखण्डन मुनिजनमानसहंस जय जय देव हरे तृतीयं पद्यं कालियविषधरभञ्जन जनरञ्जन यदुकुलनलिनदिनेश जय जय देव हरे कालियविषधरभञ्जन कालियश्चासौ विषधरश्च तं भञ्जयति इति तस्य सम्बोधनम् विषधरः सर्पः कालियाख्यस्य कालियनाम्नः सर्पस्य भञ्जन तिरस्कारक कालियाभिध सर्पदमन कालियमर्दक कालियस्य गर्वभङ्गात् जनरञ्जन जनसन्तोष जनान् स्वभक्तान् दुष्टनिग्रहात् मधुरवचनाच्च रञ्जयतीति तस्य सम्बोधने बालकृष्णस्य महाविषधर गर्वशमनात् जनानाम् आह्लादः अभूत् हे जनरमण पुनः किं भूत यदुकुलनलिनदिनेश नलिनं कमलं दिनेशः सूर्यः यदूनां कुलं वंशः तदेव नलिनं तस्य दिनेशः सविता प्रकाशकः यदुकुलम् एव नलिनं तस्य प्रकाशकत्वात् दिनेशः सूर्यः इव तत्सम्बुद्धौ यादव पंकज बन्धो हे देव हरे त्वं जय जय कालीय विषधर भञ्जन जनरञ्जन यदुकुलनलिनदिनेश जय जय देव हरे चतुर्थं पद्यम् मधुमुरनरकविनाशन गरुडासन सुरकुलकेलिनिदान जय जय देव हरे मधुमुरनरकविनाशन मधुश्च मुरश्च नरकश्च मधुमुरनरकाः दैत्यविशेषाः तान् विनाशयतीति तस्य सम्बोधने मध्वादीनां विनाशकृत् दैत्यान्तक हे मधुसूदन हे मुरारे हे नरकान्तकारिन् दुष्ट विनाशन गरुडासन गरुडः आसनं यानं यस्य तत्सम्बुद्धौ हे गरुडवाहन सुरकुलकेलि निदान निदानं मुख्यकारणम् आदिकारणं केलिः क्रीडा सुराणां कुलं समूहः तस्य केलिः स्वच्छन्दविहारः तस्याः केल्याः निदान असुराणां निधनेन सुराणाम् अकुतो भयत्वात् इति भावः देवानाम् आनन्दवर्धन दुष्टविनाशनेन देवानां सन्तोषकारण जय जय देव हरे मधुमुरनरकविनाशन गरुडासन सुरकुलकेलिनिदान जय जय देव हरे पञ्चमं पद्यम् अमलकमलदललोचन भवमोचन त्रिभुवन भवन निधान जय जय देव हरे अमलकमलदललोचन अमलं शुद्धं यत्कमलं तस्य दलं तद्वल्लोचने यस्य तस्य सम्बोधने अमलकमलदले प्रफुल्लपद्मपत्रे इव लोचने यस्य सः तथा तस्य सम्बुद्धिः विमलाम्बुज दलनेत्र राजीवलोचन पद्मपत्र विशालाक्ष भवमोचन भवखण्डन इति द्वितीये पद्ये दृष्ट भवात् संसारात्
भक्तान् मोचयति इति, मुक्तिं प्रापयति इति तस्य सम्बोधनं। भवमोचन, संसारमोचन, संसारक्लेशहर, मोक्षप्रद, त्रिभुवनभवननिधान, त्रयाणां भुवनानां समाहारः त्रिभुवनम्। त्रिभुवनम् एव भवनं, तस्य निधानम् आश्रयः तादृश। निधानम् आश्रयः आधारः अथवा निधिः अमूल्यरत्नमित्यर्थः। यद्वा त्रिभुवनस्य भवनम् उत्पत्तिः, त्रिभुवनभवनस्य समुत्पत्त्यादिकारण। यद्वा त्रैलोक्यव्यापक, त्रैलोक्यवासिन्। जय जय देव हरे। अमलकमलदललोचन भवमोचन त्रिभुवनभवननिधान, जय जय देव हरे। षष्ठं पद्यम्। जनकसुताकुचभूषण जितदूषण समरशमितदशकण्ठ, जय जय देव हरे। जनकसुताकुचभूषण, जनकस्य सुता सीता, जनकसुतायाः कुचयोः स्तनयोः भूषण सीतावल्लभ। जनकसुता कृतभूषण इत्यपि पाठोऽस्ति। कृतं भूषणं येन सः कृतभूषणः, कृतं शोकनिवृत्तिकादिभूषणम् अलङ्करणं येन स तथा। जनकसुतायाः कृतभूषण, यद्वा जनकसुतया कृतं भूषणं यस्य तथाविध। हे सीताकृतालङ्कार, यद्वा हे कृतसीतालङ्कार। जितदूषण, जितः दूषणः येन। दण्डकारण्यचरः राक्षसविशेषः दूषणः। रामायणसन्दर्भं स्मरामः। खरदूषणनाशन, यद्वा जितानि तिरस्कृतानि दूषणानि दोषाः येन तादृश दोषरहित। समरशमित दशकण्ठ, दशकण्ठः रावणः। समरे सङ्ग्रामे युद्धे शमितः शान्तिं प्रापितः दशकण्ठः रावणः येन स तथा। तस्य सम्बोधनं। समरशमित दशकण्ठ, युद्धे संहारितः नाशितः रावणः येन तादृश। हे रावणघातक, जय जय देव हरे। जनकसुताकुचभूषण जितदूषण समरशमितदशकण्ठ, जय जय देव हरे। सप्तमं पद्यम्। अभिनवजलधरसुन्दर धृतमन्दर श्रीमुखचन्द्रचकोर, जय जय देव हरे। अभिनवजलधरसुन्दर, अभिनवः नवीनः च असौ जलधरश्च सजलमेघश्च इति तद्वत् सुन्दरः श्यामः तस्य सम्बोधनम्। नवजलधर सुन्दर, नूतन जलधर रुचे, हे श्यामसुन्दर कृष्ण। धृतमन्दर, धृतः मन्दरपर्वतः येन तादृश। क्षीराब्धि मन्थनावसरे पृष्ठे धृतः मन्दराचलः येन सः तथा। तस्य सम्बोधनं। हे मन्दरधारिन्, हे गिरिधर। श्रीमुखचन्द्रचकोर, चकोरः पक्षिविशेषः। चकोरपक्षी चन्द्ररश्मिपानं करोतीति कविसङ्केतः। चकोरस्य चन्द्रिकापायी, कौमुदीजीवनः इति नामानि सन्ति। श्रीमुखं, श्रियाः लक्ष्म्याः मुखमेव चन्द्रः, तत्र चकोरः इव श्रीदेव्याः मुखाधर सुधापानकरत्वात् चकोरपक्षी इव तादृश कमलवदन चन्द्रसुधापायिन् भगवान् श्रीमुख अधरपानं करोतीति भावः। जय जय देव हरे। अभिनवजलधरसुन्दर धृतमन्दर श्रीमुखचन्द्रचकोर, जय जय देव हरे। तव चरणे प्रणता वयमिति भावय कुरु कुशलं प्रणतेषु, जय जय देव हरे। अथ कविः श्रोतृषु वक्तृषु
भगवत्प्रसादं प्रार्थयते। तव श्रीकृष्णस्य चरणे पादाम्बुजे प्रणताः वयम् इति भावय। चिन्तय त्वं जानीहि। हे पूर्वोक्तस्वरूप श्रीकृष्ण, वयं तव चरणे कृतनमस्काराः इति भावय। प्रणतेषु कुशलं कुरु, नतेषु अस्मासु कुशलं कुरु, विघ्नराहित्यं कुरु, शुभं देहि। जय जय देव हरे। तव चरणे प्रणता वयमिति भावय, कुरु कुशलं प्रणतेषु, जय जय देव हरे। श्रीजयदेव कवेरिदं कुरुते मुदं, मङ्गलमुज्ज्वलगीतं, जय जय देव हरे। हे हरे, इदं मङ्गलम् उज्ज्वलं च गीतं मुदं प्रीतिं कुरुते। कस्य गीतं? श्री जयदेव कवेः इदं गीतं। काव्यकर्तुः जयदेव कवेः मम त्वत्सम्बन्धि गीतं मङ्गलमुज्ज्वलगीतं शुभगीतं प्रौढगीतं गानमिदं मुदं कुरुते। तव भक्तानां चेतसि हर्षं जनयति। इदं गीतं गायतां शृण्वतां मुदम् आनन्दं करोति। जय जय देव हरे। श्री जयदेव कवेरिदं कुरुते मुदं मङ्गलमुज्ज्वलगीतं, जय जय देव हरे। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।